श्री गुरुगणपत्यै नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरवे नमः। हरिः ओम। ओम श्री परमात्मने नमः। अथ सप्तमोऽध्याय। श्री भगवानुवाच मय्या सक्तमनः पार्थ योगं युञ्जनमदाश्रय असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः यज्ञत्वा नेह भूयोऽन्यो जिज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिदहतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापुनलो वायु खं मनो बुद्धिरेव च अहङ्कारमित्यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्तोऽन्यां प्रकृतिं विद्मि मे परां जीवभूतां महाबाहो येदं धार्यते जगत्। यतद्योनिनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभव प्रलयस्तथा। मत्तः परतरं नान्य किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणः इव। रसोऽहमप्सु कौन्तेय प्रवास्मि शशिसूर्ययो। प्रणवः सर्ववेदेषु शब्दः खे पौरुषम्निषु। पुण्यो गन्धपृथिव्यां च तेजस् चास्मि विवावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्वि पार्थ सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस् तेजस्विनामहं। बलं बलवतां चाहं कामरागविवर्जितं। कर्माविरुद्धभूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्चैव मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैरेवि सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी योषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा। मायया परिता ज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्युक्ता एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिन्योत्यर्थमहं स च मम प्रिय। उदारा सर्व एवैति ज्ञानी त्वात्मैव विमतम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवानां प्रपद्यन्ते। वासुदेव सर्वमिति समात्मा सुदुर्लभः। कामैस्तैस्तैर्हृतज्ञाना प्रपद्यन्तेऽन्यदेवता। तं तं नियममास्थाय प्रकृत्या नियता स्वया। यो यो यां यां तनो भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम्। स तया श्रद्धया युक्तस्य तस्याराधनमीहते। लभते च ततः कामान् मयैव विहितान् हितान्। अन्तवत्तु फलं तेषां तदभवत्यल्पमेधसां। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यते मामबुद्धय। परं भावमजानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाश सर्वस्य योगमाया समावृत। मूढोऽयं नाभिजानाति लोको मामजव्ययम्। वेदाहं समितीतानि वर्तमानानि चार्जुन। भविष्याणि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहं सर्गे यान्ति परान्तप।
येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रता जरामरणमोक्षाय ममाश्रित्य यतन्ति ते ब्रह्म तद्विदु कृष्णमध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदु प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतस ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। हरिः ओम हरिः ओम हरिः ओम।